श्रीमन्महामङ्गलमूर्तये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीविश्वावसुनामसंवत्सरस्य उत्तरायणे शिशिरऋतौ फाल्गुणमासे कृष्णपक्षे अद्य अष्टम्यां तिथौ वासराद्वासरस्तु सौम्यवासरे अधिदिवसनक्षत्रे ज्येष्ठानक्षत्रे महानक्षत्रे पूर्वाभाद्रपदा नक्षत्रे कुंभस्थिते श्रीसूर्ये वृश्चिकस्थिते चंद्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु ग्रहेषु यथा यथा स्थानानि तत्सु वज्रनामयोगे बाळवनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारावायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात्कारसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु, सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।